सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन सन्यासी प्रयाणेन श्रान्तः सन् कञ्चित् ग्रामं प्राप्नोत्। तत्र कस्यचित् गृहस्य पुरतः स्थित्वा सः गृहस्वामिनम् अवदत्, महोदय, दूरप्रयाणात् श्रान्तः, बुभुक्षितः च अस्मि। किं मया अत्र भोजनं प्राप्येत इति। कृपया अन्तः आगम्यताम् इति उक्त्वा गृहस्वामी तम् अन्तः नीत्वा उपवेशनाय आसनं दत्तवान्। तस्य पत्नी प्रीत्या भोजनं परिवेशितवती। सन्यासिना आतृप्तिभोजनं कृतं। किञ्चित् कालं विश्रान्तिसुखम् अपि अनुभूतं। ततः प्रस्थानसमये सः गृहस्वामिने किञ्चित् धनं दातुम् उद्यतः। तदा गृहस्वामी अपृच्छत्, श्रीमन्, किम् एतत्? धनं किमर्थं दीयते मह्यम् इति। भवता भोजनं यत् दत्तं तन्निमित्तं दीयते एतत्, सन्यासिना उक्तम्। श्रीमन्, धनप्राप्तीच्छा मया भोजनं न दत्तं। बुभुक्षिताय अन्नदानं पुण्यप्रदम् इत्यतः मया भोजनं प्रदत्तं, गृहस्वामी अवदत्। भवता धनप्राप्तीच्छया भोजनं न दत्तम् इति तु सत्यमेव। मानवीयतादृष्ट्या एव भवान् अन्नदानं कृतवान्। किन्तु भोजनं कृत्वा किमपि अदत्त्वा गतं चेत् अहम् अधमर्णः भवेयं ननु? धनं स्वीकृतं चेत् अहं पापभाग् भवेयम्। न प्राप्यते भवता पापं, भवता पुण्यकार्यं कृतं। मया दीयमानं धनं स्वस्य निमित्तम् अनुपयुज्य पुनरपि अन्नदानं यदि क्रियेत तर्हि भवता पुनरपि पुण्यं प्राप्येत। एतादृशस्य पुण्यकार्यस्य परम्परा सदा अनुवर्तेत। अतः संकोचं विना धनं स्वीक्रियताम् इति उक्त्वा सः सन्यासी अनुरोधपूर्वकं तस्मै गृहस्वामिने धनं दत्त्वा ततः निर्गतवान्। तौ दम्पती तं भक्त्या नमस्कृतवन्तौ।